ॐ यज्ञोपवेतं परमं पयतं प्रजापतिर्यत्सहजं प्रस्तादायुषमग्र्यं प्रीतिमन्तु शुभ्रं यज्ञोपवेतं बलमास्तु काढ समाज nebar यज्ञोपवेतं। नमस्कार देव वारे यानं चलो माहित ना याम सखियो अर्जू अर्जू लस्य मोजी थे ना वार वार अर्जू अर्जू मारा अर्जू। सारी सारी फिट फिट आसन ओम ऐसे सुंदर मंत्र सिंहासन सुंदरी वेणुगात्र पाद चैंपियन तेजगात्र तेजहन समाल बंधम गुंदुनमा समाल बंधम गुंदुनमा गंधली परम निवा गंधली परम निवार गंधली क्लीं पृथ्वी आधार शक्ति क्लीं पृथ्वी आधार शक्ति त्रय मारित से अर्गो नमा पुष्पो नमा कैर पृथ्वी माताय नमस्कारान् ओम पृथ्वी तया धता विष्णुदाय पयत्र गुरुचा स्वस्ति श्री गणेशाय नमः। ओम शुक्लां वरदनं विष्णुं शेषवर्णं चतुर्भुजं प्रसन्नवर्णं ध्याये सर्वविघ्नोपशमः प्रीत्यार्थं पूजितो या अखण्डमण्डलाकारं या चराचरं तत्पदं दर्शनीयं तस्मै श्रीगणाधिपतिमलाभस्तीषां दयस्तीषां कुतस्तीषां परम् शत्रूणां गुरु ब्रह्मा गुरु विष्णु गुरु साक्षात् गुरुरेव जगत् सर्वं तस्मै श्री गुरुवे नमः। गुरुवे परम गुरु परम गुरु परमाचार्य इतनादि सिद्ध्यो नमः। हृदये भूपादयो भुवाजानुमानाभो जना हृदये तपा साहित्यं शिरसे ओम नमः। उष्भ्यां नमः दिव्यां नमः मज्भ्यां नमः नखभ्यां नमः कनिष्ठकाभ्यां नमः करतलका पश्यं भूपादयो भुवाजानो वर्ण्यं कण्ठमानाभो जना हृदये तपा साहित्यं शिरसे ओम हृदयाय नमः। चक्षु नास्ति ललाटे शिरसे शिखाय वाष्ट महाकवचाय होम जननेत्र अस्त्राय आसनस्य भूताते शिवाय विघ्नहर्ता छेके मार फेक्यो पेठ केरे प्राणायाम करोति। ओम भू ओम भवा ओम महासजन तप साहित्यं गायत्री नमः। ओम भूर्भुवः तत्सवितुर्वरेण्यं भर्गो दिवसे धीमहि धियो यो न प्रचोदयात् सावित्री नमः। ओम भूर्भुवः तत्सवितुर्वरेण्यं भर्गो दिवसे धीमहि धियो यो न प्रचोदयात् सरस्वती नमः। ओम भूर्भुवः तत्सवितुर्वरेण्यं भर्गो दिवसे धीमहि धियो यो न प्रचोदयात्। मारा निकुन तीर्थस्नियं तीर्थमेव समानं प्रख्यानु वसु पायत्रमासे लगे पायत्र वसु पायत्रमासे शब्दार मंत्र वसुना पायत्रमासे सहस्रार आक्षिमां रायस्पोषेण बहुला भवन्ति बलसमाय लाग ओम मनोरथा शत्रूणां भजनाशस्तु मित्रूणां मुजस्तव आयुरारोग्यमैश्वर्यमेतत्कृत्यमस्तु त्वं जीवतं शरदशतं रक्षानुग्रहण त्वं जीवतं शरदशतं रक्षानुग्रहण मुष्कान्त्रयत्मगिरिपाने पानष्टिक्यां परमात्मनि पुरुषोत्तमाय पाञ्चभूतात्मकाय विश्वमन्तर्नाथाय आत्मीय नारायणे आधार शक्ति समाल बंधम गुंदुरमा आधार शक्ति समाल गंधली परम निवारित आधार शक्ति अर्गो नमा पुष्प हे मुष्कांत्रय निर्मल आधार शक्ति अर्गो नमा पुष्प करियतन टेकहन सुप्रकाशो महादीप तीव्र प्रसिद्ध करू दुपष्ट टेकहन वनस्पति रसो आधार सर्वदेवाना दुपयम परगल सूर्य भगवान सुन ध्यान करू निर्मल स्मरण टेकहन नमो धर्म निदानाय नमः साक्षात् प्रतीक्ष देवाय भास्कराय नमो नमः सर्वैवात गंध अर्गो नमा सुप्रकाशो त्रयतन अर्गो नमा पुष्प नमो वनस्पति अर्गो नमा त्रयतन अर्गो नमा पुष्प नमः इत्यन इत्यन अर्गो नमः पुष्पम नमः सूर्य भगवान से ध्यान के निर्माण सदन अर्गो नमः पुष्पम नमः यात्रास्य माता रेटे वासानि ओम यात्रास्य माता ने पितान पर प्राप्त तत्रम दीपम शरणं प्रवदात्मेनात्मे आधार शक्ति दीप दुख संभ्रम आतव चितो आज भद्रमासस्य कृष्ण भगिनी महापरिदर्शन श्रीनिवास सनन्यताय माष्टुकामनि बलि व्यावसाय अनुमति कृपाचार्य महारकन्य परशुराम साप्तचर्य जीवाभ्य जन्म सुदेतव्य दीप दुख रस्तो दुर्गो नमः दुर्गो नमः संवसजामि हृदयं संवसजामि हृदयं संवसजामि हृदयं संवसजामि हृदयं संपृष्टो मनोस्तु वरितमात्मसु सम्प्रिय ममात्मसु सम्प्रिय सम्प्रिय तनो मम रेचमारत्रयनस्पष्टं याः काव्यरेषु दिवसे धीमहि धियो यो न प्रचोदयात् सरस्वती नमः। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो दिवसे धीमहि धियो यो न प्रचोदयात् विद्महे लक्ष्मी नारायणाय तन्नो विष्णु प्रचोदयात् विद्महे लक्ष्मी नारायणाय तन्नो विष्णु प्रचोदयात् विद्महे लक्ष्मी नारायणाय तन्नो विष्णु प्रचोदयात् आशु बलि व्यवसाय हनुमति कृपाचार्य मार्कण्डे परशुराम साप्तिच्या जीवाव्या जन्म फेकन को त्रय निर्माण अर्चमहं पुरुषे ओंकार शुभ आश्वथामी बलि व्यवसाय हनुमति कृपाचार्य मार्कण्डे परशुराम साप्तिच्या जीवाव्या जन्मोत्सव तीर्थव्य त्रय निर्माण पेटकं यदमासनं नमः यदमासनं आश्वथामी बलि व्यवसाय हनुमति कृपाचार्य मार्कण्डे परशुराम साप्तिच्या जीव जन्म फेकन को त्रय निर्माण युष्मानं पूजामि त्वं पूजति आश्वथाम्यं बल्यं व्यवसायं हनुमतिं कृपाचार्य मार्कण्ड्यं परशुरामं साप्तचर्य जन्मोत्सव तीर्थव्य लगे फेकन कुन्ते आवाशयन्तुम् आवाहयामि। आवाहन मैं गई बरगान बरगान माल लागी आवाहयामि प्रिमी यम अंगासना तन्तुन प्रणव संग पुनरेन्दु भास्कर सहस्ररूपम वारा कपिल नरके सोग्य मुरत्यम गुणाय देव जैनो मदन प्रीति आवाहितु तथैव चराचरम माला दरा चेतव्य परमात्म मूर्ति सर्वज्ञनाथ परमेश्वर सर्व शक्ति आगच्छमि कुरु दैमां प्रतिमां भजस पूजा ग्रहान् मदनाग्र्य कामयागावामि अभयमकर्षङ्क सर्वरुहम शक्ति गदावरफलानि च व्यग्ररूपं लक्ष्मी सरस्वती कर्दश पञ्चवक्त्रम् भूयाजिभेष्टफलदो वामावाहयामि मनसैमात्म भीमे मायापुरे रतैपङ्कसन्निविष्टं सदा नदी विमलजलाभिषेकं बाबा पुष्पहर्महर्जयामि गौक्षीराम्बम् पुण्डरीकायातिशां भूषताङ्गम श्रीभूमि अर्चितं योगपीठे जय ज्योतिमहन्तं सर्वकारं विष्णुमावाहयामि उमाशुराम पल्लिवासुमति मार्कण्ड्य परशुराम सप्तचर्योजन स्वावाशयन्तु मावाहयामि भगवान् पुण्डरीकाक्ष भक्तानुग्रहकारक भगवान् पुण्डरीकाक्ष भक्तानुग्रहकारक अस्मद्दैर्धृत्यनं सान्निधानं कुरु भगवान पादश्यामरतं विमाशु पल्ली व्यास उन्मति कृपाचारी मार्कण्ड्य पुरुष सप्तचर्योजन यदम पादन पादनवात पाद्यं नमः। पादशीषे निवारित पादशीषे निवारित पुनः शृणुति निवासान पुनः शृणुति पुरुषा सहस्र अग्धा सहस्र पाता सा भूम्यां विश्वपत तत दश कुल पुरुषनेतिरोहिता इत वानसि मयमत्यजस्य पुरुषो पादो वस्त्रिपादश्याम्रतं यत्पुरुष इह इक इत्वं जातमग्रेता ब्रह्मणसि मुखमसि बाहुरजनि गुरु तदासि पद्माशु समावर्त लोकान् कल्पयन् सप्तसया सङ्गकृततीनाकमहिमा सजन यत्र पूर्वी साजा सन्तति अश्वत्थाम्नि बलि व्यवसाय अनुमति कृपाचार्य मार्कण्ड्य परशुराम सप्तचर्य जन्मसुदेताभ्य एकमीशे स्नानं परकल्पयामि एकमीशे स्नानं परकल्पयामि नमः एकमीशे स्नानं परकल्पयामि नमः। ब्रह्ममाल्य ब्रह्मण ब्रह्मवर्चसि जायतामस्मिन् राष्ट्रे शूरो महारथो जायतां निरुजायतां निकामि निकामिन वर्षन्तु क्षमानुकल्पतामश्वत्थाम्नि बलि व्यवसाय अनुमति कृपाचार्य मार्कण्ड्य परशुराम सप्तचर्य जन्मोत्सव देवताभ्य जन्मोत्सव देवताभ्याः एकमीशे स्नानं पञ्चदश स्नानं परकल्पयामि नमः। वजसे शिवसे बलमसे पृथिवसे देवानां धाम्नामसे विश्वमसे ॐ भूं भव महसा जनतपाशुसाम्नि बलि हनुमति कृपाचार्य मार्कण्ड्य परशुराम सप्तचर्य जन्मोत्सव देवताभ्यः षोडश स्नानं परकल्पयामि नमः। ॐ ब्रह्मकमिजामये सुगन्ध्यं पुष्टिवर्धनमुर्वाकरमेव वन्दनात् मृत्युर्मोक्षमाम् अमृत। ॐ नमः शम्वाय च मे भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवराय च ॐ नमः शिवाय ॐ जय शिव शङ्कर ॐ नमः कृष्ण कृष्ण समागम सर्वकार्यमीरमलं विशेषु आशु परिष्ण मनोकामना सिद्धार्थमाशु धामने बलि व्यास अनुमति कृपाचार्य मार्कण्ड्य परशुराम प्राप्त जन्मोत्सव देवताभ्यां मन्त्र गुणकं परकल्पयामि नमः। मुदुवाते रीति मुदुखीरन्ते सिन्व माधुगीरुपमन्तना शकरार्याशु बलि व्यवसाय हनुमति कृपाचार्य मार्कण्ड्य परशुराम सप्तचर्य जन्मोत्सव देवताभ्यः आह मंत्र मंत्र स्नानं परकल्पीय मधुवाते मधुखीरन्ते माधुगीरुपम शकरार्याशु बलि व्यास हनुमति कृपाचार्य मार्कण्ड्य परशुराम सप्तचर्य जन्मोत्सव देवताभ्यः मन्त्र स्नानं परकल्पयामि नमः। सॉरी हाँ। यह रोजन अलन शुद्ध जले सूर्य जागरवासं समञ्जिति विष्णुर्यत् परमं पदं विष्णुर्यत् परमं पदं प्रीतिग्रहता अग्न्यारात्या परवायुषन्मारा प्रीतिग्रहता अग्निहारात्रिका वलमालयतन संप्रीतिग्रहता अग्निहारात्रिका खोबरी पिगमेंट वॉश माझा. इसके? رٔٹِو پوش دٔچھِس اَتھس منٛز۔ یتھ منٛز۔ جنم۔